यजमानस्य सह कुटुम्बस्य गोत्रेभ्यः नानाभ्यः आयुष्याभिवृद्ध्यर्थं सह कुटुम्बस्य क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष सांसर्गिक चतुर्विध पातक दुर्तक्षय द्वारा धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवाञ्छा फलसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् आदित्य ये ग्रहाः अरिष्ट स्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त अतिशय शुभफल एकादश स्थान फल अवाप्यर्थं मा शनीश्वर जयन्ती महापर्वणि पुण्यकाल स्थिरवासर मास अमावास्या प्रयुक्त अन्योन्य ब्राह्मण सहायेन यथाशक्ति महागणपति लक्ष्मी गणपति देवता सहित शनीश्वर ग्रह होम सहित अघोर पाशुपत मंत्र हवन सहित मृत्युंजय सुदर्शन हवन सहित लक्ष्मी देवता अनुग्रह सिद्ध्यर्थं लक्ष्मी हवन लक्ष्मी मूलमंत्र संपुटित लक्ष्मी हवन सहित श्री रुद्र हवन सहित कालभैरव हवन सहित महाकाली हवन कर्म मृत्युंजय हवन सहित यजमानस्य सुदर्शन होमाख्यं कर्म करिष्यमाणः यजमानस्य भूत भविष्यतो वर्तमानेषु शत्रु अतिशत्रु नीच अतिनीच अस्तमित अपराजिताः लत्तज पादज दृष्टज भावज रूपज जरस्मिज यामलोक्त जरस्मिज यामलोक्त चक्रवशातो आध्यात्मिक आदिदैविक आदिभौतिक दुःखत्रय निवृत्त्यर्थं भौम अंतरिक्ष दिव्य महोत्पाद दर्शन सूचित आगामी सर्वारिष्ट परिहार द्वारा सततं शुभफल अवाप्यर्थं परमंत्र परयंत्र परतंत्र परकट्टु परधोम परप्रयोगान् शीघ्रं परिहार द्वारा क्षिप्रमेव आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं यजमानस्य कुमारस्य कुमार्याः सकलविद्या अभिवृद्ध्यर्थं सकलविद्येषु ज्ञापकत्व सिद्ध्यर्थं उत्तरोत्तर उन्नत विद्या उन्नत उद्योग प्राप्त्यर्थं अलक्ष्मी अलक्ष्मी परिहार द्वारा श्री महालक्ष्मी स्थिरनिवास सिद्ध्यर्थं यजमानस्य गृहेषु व्यापारेषु समस्त नरदिष्टि नरघोष नरपीडा परिहारार्थं समस्त वास्तुदोष परिहारार्थं क्षिप्रमेव अपमृत्यु परिहार द्वारा दीर्घायुष्य आरोग्यता सिद्ध्यर्थं अन्योन्य ब्राह्मण सहायेन यथाशक्ति हवनाख्यं कर्म करिष्यमाणः आदौ यजमानस्य संकल्पित नानागोत्रोद्भवस्य नानाभेस्य जन्मजातकरीत्या गोचारवशात् चंद्रलग्नवशात् अष्टमशनि अर्धाष्टमशनि कंटकशनि योगशनि दाम्पत्यशनि एलिन परिहारार्थं अन्योन्य ब्राह्मण सहायेन हवनाख्यं कर्म करिष्यमाणः आदौ मंडपाराधना सहित महागणपति पूजाख्यं कर्म करिष्ये आदौ निर्विघ्नेन समाप्यर्थं महागणपति पूजनं करिष्ये तरङ्गकलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षैरभ्यर्च्य ओं कलशस्य विष्टकण्ठे रुद्रमासितः मूले तत्र हितो ब्रह्मा मध्ये माताप सम्राडाप विराडाप स्वराडापश्चन्दः गुस्यापज्यादिगस्यापयजगस्यापच्चमां सर्वा देवता आपोर्भोस्रापों गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सङ्ग्रहो आयान्तो श्रीमहागणपतिपूजार्थ पूजाद्रव्याणि संप्रोक्ष्य देवं संप्रोक्ष्य आत्मानं च संप्रोक्ष्य ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामोऽस्रवस्तमो ज्येष्ठराजं ब्रह्म। ब्रह्मणा ब्रह्मणस्सर आनशन्नन्न अदविसे साधन वक्रदण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वदा महागणपतये नमः। ध्यायामि ध्यानं समर्पयामि। असनीते पुनरस्साचक्षप्राणमिहनोः देहभोगञ्जक्कस्येम सूर्यमुच्चरन्दमनुते मृडयानस्यमृतं वै प्राण अमृतमापः प्राणानि वेदास्तनक्वैदे स्वामिन् सर्वजगन्नाथ यावत्तूजावदानक तावत्तन्दिवामेनाम्बे सिन् सनदिङ्गरो महागणपतये नमः। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं करो महागणपतये नमः। ध्यायामि ध्यानं समर्पयामि नमः। दिव्यश्री चन्दनं समर्पयामि। आयने परायणे दुर्वारोद्धपुष्णीयदाश्च यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सारं यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सारं वरस्तादायुष्यमग्निमृतमञ्जरभ्र यज्ञोपवीतं बलमस्तेजः महागणपतये नमः। यज्ञोपवीतार्थं पुष्पाञ्जलिं समर्पयामि। गन्धद्वारान्तराधनानशाब्देनोदकापूयमानः अवेन्द्राक्षरण्याभिषाः नदनो देवशोभा महागणपतये नमः। वस्त्रार्थम् अक्षरान् समर्पया वस्त्रयुग्मं समर्पयामि। एवं गन्धद्वारा अन्तराधरः नित्यपुष्टाङ्ग्रीशिनीः ईश्वरेको सर्वभूतानां तामिह श्रेय दिव्यश्री चन्दनं समर्पयामि। आयने देवरायने दूर्वाहारोऽन्तु पुष्णीय दास्य पुण्डरीकानभद्रस्य गृहा इमे अलङ्करणार्थं हरिद्रादि कुङ्कुमविलेपनं समर्पयामि। पुष्पैः पूजया अक्षयैः पूजयामि। सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकन्यकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूमकेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, गजाननाय नमः, वक्रदण्डाय नमः, शूर्पकर्णाय नमः, हिरम्बाय नमः, स्कन्दभोरजाय नमः, सर्वसिद्धिप्रदायकाय नमः, महागणपतये नमः। नानाविध परिमलपत्रपुष्पाक्षराणि समर्पयामि। धूपं नानागन्धे धनयिता सुतयिता आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां महागणपतये नमः। धूपमाग्रापयामि। दीपं साचन्द्रवत्तसंयुक्तं वन्दनायतं रया प्रधानमङ्गलं दीपं त्रैलोक्यनिभरावः अख्यादीपं रयस्यामि देवाय परमात्मने त्राहिमान् नरकाघोरा दिव्यज्योतिर्नमोऽस्ते। दीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। नैवेद्यम् महागणपतये नमः। सज्जस्कालावसरार्थ गडो दाडिमी फलान् वेदयामि। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम यानाय स्वाहा, ओम दानाय स्वाहा, ओम दवानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतापिदानमसत्रापं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, श्रद्धाचमनीयं समर्पयामि। ताम्बूलं भुगीफलैः कर्पूरे नागवल्लीदलयितं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां महागणपतये नमः। ताम्बूलं समर्पयामि। ताम्बूलचरणान्तरम् आचमनीयं समर्पयामि। अरमङ्गलनीराजनदीपं पूर्णं ददाति। अरव्यादानेति एकदा ब्रह्मणोपहरति, एकदैवेजमान आयुस्तेजो ददाति। मङ्गलं भगवान् विष्णु, मङ्गलं मधुसूदनः, मङ्गलं पुण्डरीकाक्ष, मङ्गलानां च मङ्गलं। घृतवर्चशास्त्रे कर्पूरशकलैः सदा नीराजनं मया देव गृहाण गणनायक महागणपतये नमः। आनन्दकर्पूरमङ्गलनीराजनं दर्शयामि। नीराजनान्तरम् आचमनीयं समर्पयामि। नमस्करोमि रक्षान्ता नमः पार्वतीपतये। हर हर महादेव हर। महागणपति भगवान् की जय। सुमुखस्य ग्रन्थस्य कुलगजकन्यकः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालेन्द्रो गजाननः वक्रदण्डशूर्पकर्णो हेरम्बः षोडशेतानि नामानि यः पठे शृणुयादपि विद्यारम्भे वाहे प्रवेदे निर्गमे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्य न जायते। महागणपतये नमः। पादारविन्दयोः दिव्यसुवर्णमन्त्रपुष्पं समर्पयामि। यानि कानि च पापानि धर्मान्तर्गतानि च तानि तानि प्रयच्छन्ते प्रदक्षिणपदे पदे। पापाहं पापकर्माहं पापात्मा पापदं भवात् त्राहिमान् देवा शरणाथवत्सरान्यदाशरन्नास्ते तमेव चरणं मम सात्कारुण्यभावेन रक्ष रक्ष गणाधिपा। महागणपतये नमः। प्रदक्षिण नमस्कारान् समर्पयामि। चित्रमाच्छादयामि। चामरेण बीजयामि। नृत्यं दर्शयामि। गीतं श्रावयामि। आन्दोलिकानारोहयामि। अश्वानारोहयामि। गजानारोहयामि। समस्तराजोपचार शिक्षोपचार भक्त्योपचार पूजा समर्पयामि। यस्य स्मृत्यादनामोक्षरपः पूजाक्रिया जो योनन्दमोदायाते सद्यो वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनो गणाधिपा यत्तोजितं मया त्वया देवा परिपूर्णं दुरस्सुरे। अनया ध्यानावाहना षोडशोपचारपूजनेन भगवान् सर्वात्मन् श्री महागणपदेवता सुप्रीता सुप्रन्नावरदा भवतोत्तरे शुभकर्मण्यविघ्नमस्तु भवन्तो ब्रुवन्तो उत्तरे शुभकर्मण्यविघ्नमस्तु महागणारप्रसादं सरसा गृह्णामि सहस्रपरमादेवी चरमूलाधराङ्करा सर्वकं हरतमे बाबा धौर्वादशप्ननाशिनी महागणपतिप्रसादसिद्धिरस्तु यज्ञेन यज्ञमेन्द्रेवास्ता निर्माणः प्रथमान्यारन्न तेहनागमहिमानस्यन्ते त्रपूर्वे सार्जान् देवाः आयुर्देहि शोदेहि श्रियं सौख्यं च देहि मे पुत्रान् पौत्रान् प्रपौत्रांश्च देहि मे गणनायक महागणपतये नमः। यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च। गणपतिं लोकपालकमावाहयामि स्थापयामि बोधयामि। ओम इदं विश्वचक्रमे ओम ब्रह्मदेवानां रविकविनाजरिप्राणां महिषामृगाणां दृढारुद्राणां अगस्त्यलोनानां सोमः पवित्रवच्चे द्रवन्न ब्रह्माणं लोकपालकमावाहयामि स्थापयामि बोधयामि स्थापयामि बोधयामि। गणानान्तागणपतिं भवामहे कविन्दवेनावास्रस्तमा ज्येष्ठराज ब्रह्मणां ब्रह्मणस्राणशृण्वन्नादवेसेदानां गणपतिमावाहयामि स्थापयामि बोधयामि। क्षेत्रस्य वदनामेकमहितेन वदयामि रामश्रमरेत्नाथनामरातेतृतेः क्षेत्रपालकमावाहयामि स्थापयामि बोधयामि। ईशानमावाहयामि स्थापयामि बोधयामि। अष्टदिक्पालकदेवतामावाहयामि स्थापयामि बोधयामि। ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये ब्रह्मणे वरणस्य देवोच्चारणया सावस्राजके दत्तायामि ब्रह्मणा वन्दमानस्राजाः यज्ञवस्त्रार्थ वस्त्रयुग्मार्थ अक्षरान् समर्पयामि। एकदा ब्रह्मणोपहरति एकदेव यजमानः यत्तेजो ददाति मङ्गलं कौसलेन्द्राय महनीयगणात्मने चक्रवर्तितनुजाय सार्वभौमाय मङ्गलम्। नीराजनं दर्शयामि। नीराजनान्तरं आचमनीयं समर्पयामि। मण्डपस्य आवाय सर्वेभ्यो देवताभ्यो नमः। नीराजनं दर्शयामि। नीराजनान्तरं आचमनीयं समर्पयामि। नमस्करोमि। रक्षान्तरं पार्वतीपतये हर हर महादेव हर। ओं दादा धातृणा ओं तत्पुरुषाय महादेवाय धीमहि तन्नो रुद्रः त्रिपर्यग्निं उदकद्वास्य अङ्गारान् तत्रोप्य उदकग्राभ्यां पवित्राभ्यां नराहार आद्यन्तरपूजा प्रागारभ्य पश्यामि त्वाः पुनः प्रागेव समाप्तिः। प्रक्षाल्य प्राग्नमग्नौ पवित्रे अनप्रदत्ते वामदक्षिणास्ताभ्यां सुक्ष्रवावग्नौ प्रदत्य वामदक्षिणास्ताभ्यां सुक्ष्रवावग्नौ प्रदत्य त्रिभिः दर्भाग्रैः संरभ्य त्रिभिर्दर्भाग्रैः संरभ्य पुनः प्रतितप्य प्रोक्ष्य सरस्वतेन मन्यस्व देवदवितः प्रसुव। ओम ओम भूर्भुवः भूर्भुवस्सुवस्सु ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। देवाय सवित्रे तन्नो मम। ओम सर्वजनं मे नमानय स्वाहा स्वाहा। सर्वत्र श्री लक्ष्मी महागणपतये तन्नो मम। तस्यवस्तेज्या चरमध्या शनैश्वरग्रहाय इदं न मम। तस्यवस्तेज्या चरमध्या द्रवदाय अभिकार्या हव्यप्रच्य विकारेते ओं नमो भगवते महासुदर्शनाय धारापरीताय सर्वदीक्षावनराय हुङ्गट् पतञ्जले स्वाहा स्वाहा। ओं विजयवल्ली चक्रवल्ली समेत महासुदर्शनाय इदं न मम। तस्यवस्तेर्या चरमध्या महामृत्युञ्जयाय इदं न मम। तस्यवस्तेर्या चरमध्या द्रवदाय अभिकार्या हव्यप्रच्य विकारेते ओं कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। कालभैरवाय इदं न मम। तस्यवस्तेर्या चरमध्या द्रवदाय अभिकार्या हव्यप्रच्य विकारेते ओं श्रीं ह्रीं श्रीं श्री महालक्ष्म्या इदं न मम। तस्यवस्तेर्या चरमध्या द्रवदाय सागरद्रवदाय अभिकार्या हव्यप्रच्य विकारेते असव्यस्थाम्रो अर्वादेन मिश्रा भूतानिदृष्टामृतयातेन स्वाहा। श्रीरुद्राय श्रीरुद्राय इदं न मम। इदोपदेशं प्रदानादेर अघोर पार्श्व। ओम। अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वद्रवेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ ह्रीं स्फुर स्फुर परस्पर परस्पर घोर घोरतरदोपजट प्रजट प्रजटापमम गह गह वन्दे वन्दे घातय घातय हुं फट् स्वाहा स्वाहा। अघोरायेदन् अघोरमन्त्रायेदन्न मम काली काली। ॐ क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों दक्षिणकालिके क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों हुं फट् स्वाहा स्वाहा। दक्षिणकाली इदं मम स्वाहा। ॐ विधिनाहन्त्वादिपदिकं हवामहे कविं कवीनामवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परान् शृण्वन्नधुरेशेरसादनं स्वाहा। ॐ प्रियाहन्त्वा प्रियपदिकं हवामहे कविं कवीनामवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परान् शृण्वन्नधुरेशेरसादनं स्वाहा। गणपतिकं हवामहे कविं कवीनामवस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्परान् शृण्वन्नधुरेशेरसादनं स्वाहा। ग्रन्थाय स्नेहवरदाय श्रीवरदमूर्तये नमो नमः स्वाहा। नमो व्रातपतये नमो गणपतये नमस्ते सुलम्बोदराय ग्रन्थाय विनाशनाय वरदाय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम शांति शांति शांतिः। ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरदा स्वाहा स्वाहा। ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरदा द्रवद्रव्ये रमाय स्वाहा स्वाहा। ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरदा द्रवद्रव्ये रमाय स्वाहा स्वाहा। ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरदा द्रवद्रव्ये रमाय स्वाहा स्वाहा। ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरदा द्रवद्रव्ये रमाय स्वाहा स्वाहा। ओम ह्रीं क्लीं क्लीं गणपतये वरदा द्रवद्रव्ये रमाय स्वाहा स्वाहा। ओम ह्रीं रञ्जिताय पण्डेक्षकदा चोलपरपाठाङ्गतद्राय श्रीं ह्रीं क्लीं सर्वजनसंरक्षकाय सर्वलक्ष्मीप्रदाय सर्वलोकवशीकरणाय ह्रां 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 आं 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 क्लीं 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 पाशाङ्कुशाभ्यां सकलराजमण्डलं यजमानस्य वरमानयजमानय क्लीं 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 सकलविषादनिवारणं कुरु कुरु रं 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 ह्रां ह्रीं ह्रौं शं सकलभूतप्रेतविषादबद्ध ब्रह्मराक्षस यक्षिणी मोहिनी शोलिनी चतुष्षष्टियोगिन्या सकलभूतवेतालग्रह शाकिनी ढाकिनी विद्वंसनं कुरु कुरु प्रों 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 सकलचौरभयं निवारय निवारय ठं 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 शत्रुमण्डलं स्तम्भय स्तम्भय ग्लौं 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 सकलविघ्नान् विध्वंसय विध्वंसय सौं श्रीं यजमानस्य मनोरथं सारय सारय। ॐ श्रीं ह्रीं क्लीं श्रीमहागणपतये हुं फट् स्वाहा स्वाहा। अस्य यजमानस्य सङ्कल्पितरणगोत्रोद्भवस्य नानानामधेयस्य कुमारस्य कुमार्याः जन्मजातकरीत्या गोचाररीत्या जन्मलग्नवशात् अष्टमशनि अर्धाष्टमशनि कंटकशनि योगशनि दाम्पत्यशनि एरिन नाडशनि दोष परिहारार्थम् अन्योन्य ब्राह्मण सहायेन आदित्यादि नवग्रहदेवता पूर्वक आदित्यादि नवग्रहदेवता मध्ये प्रकाशित शनीश्वर ग्रह सहित अघोर पाशुपत मूलमंत्र हवनाख्यम अन्योन्य ब्राह्मण द्वारा कारयिष्ये। कृष्णेन वर्तमानैवेशं नमृतमत्यं च हिरण्येन सुतारेण देवयादुनामस्यं स्वाहा। अग्निदोषं प्रणीमहे वरारं विश्ववेदास्य केशकटक स्वाहा। कत्रत्राय प्रदेदे विष्णुमोदे स्वाहा। आप्याय सर्वेदे विष्णुरस्व वृष्णें भवाय स्वाहा। सुमेनमो विश्वार्वेदाग्निञ्च वामस्य विष्णुवेदि स्वाहा। गौरेवि my सल्लाकटेकवदे स्वाहा। त्रन्दे अन्यदन्दे स्वाहा। इंद्राणी माधवानि पत्नी मधुमसो मत्यस्यावरञ्जनसामरदेव स्वाहा। इन्द्रमरतयाय नवेदाराध्यादेव सुरस्य तव प्रणीते तव धर्मनाय स्वाहा। ओम विशेषतः शनैश्वरग्रहवनङ्गनिश्चये ओम जमग्निर्ग्रहस्करच्छन्नस्तवसोर्यः।